ते त्रयः पुत्राः स्वयं श्रीरेव देवता पद्मालने पद्म ऊरु पद्माक्षी पद्मसम्भवे त्वं मां भजस्व पद्माक्षी येन सौख्यं लभाम्यहम् अश्वदायि च गोदायि धनदायि महाधने धनं मे जुषतां देवी सर्वकामार्थसिद्धये पुत्रपौत्रधनं धान्यो हस्त्यस्वाजाभिस्वरथं प्रजानां भवति माता आयुष्मन्तं करोतु मां चन्द्राभां लक्ष्मीमीशानां सूर्याभां श्रियमीश्वरीं चन्द्रसूर्याग्निकर्वाभां श्रीमहालक्ष्मीमुपास्महे धनमग्निर्धनं वायुर्धनं सूर्यो धनं वसुः धनमिन्द्रो बृहस्पतिर्वरुणं धनमश्नुते वैनतेय सोमं पिबतु वृत्रः सोमं धनस्य सोमिनो मह्यं ददातु सोमिनि न क्रोधो न दमात्सर्यं न लोभो नाशुभामतिः भवन्ति कृतपुण्यानां भक्तानां श्रीसूक्तं जपेत् सदा वर्षन्तु देवि भावरिदिवो अभ्रस्य विद्युतः रोहन्तु सर्वबीजान्यवब्रह्मद्विषोजहि साङ्गगुरुवार वर्षे वर्षे प्रयुक्त सिद्धि बुद्धि समेत वृद्धिनागस्वामिने नमः पंचामृत स्नानं समर्पयामि ఈ చెంబులో నీళ్లు చల్లండి शुद्धोदक स्नानं समर्पयामि तीर्थोदकैः काञ्चन कुम्भदंस्तैर्सुवार्तैर्दैव कृपार्थार्द्रैः मयार्पकं स्नानविधिं गृहाणपादाब्जनिश्योतनदी प्रवाहः समापितु सत्यनारायण स्वामिने नमः पंचामृत शुद्धोदक स्नानं समर्पयामि स्नानानन्तरं నీళ్లు చూపించా పళ్ళెంలో వదిలేసేయండి शुद्ध आचमनीयं समर्पयामि नक्षत्र